ओम श्री गुरुभ्यो नमः। हरिः ओम। नागपाश विमोचन सर्गम्। अधोवाच महातेज हरिराजो महाबलः किमियं व्यदितासेना मूढवातेव नौर्जले। सुग्रीवस्य वचः श्रुत्वा वालिपुत्रोऽङ्गदो ब्रवीत् न त्वं पश्यसि रामं च लक्ष्मणं च महारथं शरजालाचितौ वीरा बुभौ दशरथात्मजौ शरतल्पे महात्मानौ शयानौ रुधिरोक्षितौ अधः ब्रवीद्वानरेन्द्रः सुग्रीवपुत्रमङ्गदं नानिमित्तमिदं मन्ये भवितव्यं भयेन तु विषण्णवदना ह्येते त्यक्तप्रहरणादिशः पलायन्तेऽत्र हरयस्त्रासादुत्पुल्ललोचना अन्योन्यस्य न लज्जन्ते न निरीक्षन्ति पृष्ठतः विप्रकर्षन्ति चान्योन्यं पतितं लङ्घयन्ति च एतस्मिन्नन्तरे वीरो गदापाणिर्विभीषणः सुग्रीवं वर्धयामास राघवं च जयाशिषा विभीषणं च सुग्रीवो दृष्ट्वा वानरभीषणं वृक्षराजं महात्मानं समीपस्थमुवाचः विभीषणोऽयं सम्प्राप्तोऽयं दृष्ट्वा वानरर्षभाः द्रवन्यायतसन्त्रासा रावणात्मजशङ्कया शीघ्रमेव सुसन्त्रस्तान् बहुधा विप्रधावितान् पर्यवस्थापयाख्याहि विभीषणमुपस्थितं सुग्रीवेणैव मुक्तस्तु जाम्बवान् वृक्षपार्थिवः वानरान् सान्त्वयामास सन्निरुध्य प्रधावतः ते निवृत्ताः पुनः सर्वे वानरास्त्यक्तसम्भ्रमा वृक्षराजवचः श्रुत्वा तं च दृष्ट्वा विभीषणस्तु रामस्य दृष्ट्वा गात्रं शरैश्चितं लक्ष्मणस्य च धर्मात्मा बभूव व्यदितेन्द्रियः जलक्लिन्नेन हस्तेन तयोर्नेत्रे विमुज्य च शोकसम्पीडितमना रुरोध विललाप च इमौ तौ सत्त्वसम्पन्नौ विक्रान्तौ प्रियसंयुगे इमामवस्थां गमितौ राक्षसैः कूटयोधिभिः भ्रातृपुत्रेण चैतेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्मया बुद्ध्या चालिता वृजुविक्रमौ शरैरिमावलम्बिते रुधिरेण सुमुक्षिता वसुधायामिमौ सुप्ते दृश्येते शल्यकाविव ययोर्वीर्यमुपाश्रित्य प्रतिष्ठा काञ्चिता मया तावुभौ देहनाशाय प्रसुप्ते पुरुषर्षभौ जीवन्यद्य विपन्नोऽस्मि नष्टराज्यमनोरथः प्राप्तप्रतिज्ञश्च रिपुः सकामो रावणः कृतः एवं विलपमानं तं परिष्वज्य विभीषणं सुग्रीवः सत्त्वसम्पन्नो हरिराजो ब्रवीदिदम् राज्यं प्राप्स्यसि धर्मज्ञ लङ्कायां नात्र संशयः रावणः सह पुत्रेण स्वकामं नेह लप्स्यते न रुजा पीडिता वेता बुभौ राघवलक्ष्मणौ त्वक्ता मोहं वदिष्येते सगणं रावणं रणे तमेवं सान्त्वयित्वा तु समाश्वास्य च राक्षसं सुषेणं स्वसुरं पार्श्वे सुग्रीवस्तमुवाचः सहसूरैर्हरिगणैर्लब्धशङ्कावरिन्दमौ गच्छत्तं भ्रातरं गृह्य किष्किन्धां रामलक्ष्मणौ अहं तु रावणं हत्वा सपुत्रं सह बान्धवं मैथिलीमानयिष्यामि शक्रो नष्टामि वश्रियम् श्रुत्वैतद्वानरेन्द्रस्य सुषेणो वाक्यमब्रवीत् तदा स्मदानवादेवान् शरसंस्पर्शकोविदा निजज्ञशस्त्रविदुषाश्चादयन्तो मुहुर्मुहुः तानार्तान्नष्टशङ्कांश्च पराशुंश्च बृहस्पतिः
विद्याभिर्मन्त्रयुक्ताभिरोषधीभिश्चिकित्सते तान्यौषधान्यानयितुं क्षीरोदं यान्तु सागरं जवेन वानराः शीघ्रं सम्पादिपनसादयः हरयस्तु निज विजानन्ति पार्वतीस्तामहौषधी सञ्जीवकरणीं दिव्यां विसल्यां देवनिर्मितां चन्द्रश्च नाम द्रोणश्च क्षीरोदे सागरोत्तमे अमृतं यत्र मदितं तत्र ते परमौषधी ते तत्र निहिते देवैः पर्वते परमौषधी अयं वायुस्तो राजन् हनूमांस्तत्र गच्छतु एतस्मिन्नन्तरे वायुर्मेघांश्चापि सविद्युतः पर्यस्यन् सागरे तोयं कम्पयन्निव मेदिनीं महता पक्षवातेन सर्वद्वीपमहाद्रुमाः निपेतुर्भग्नविटपाः समूला लवणाम्बसी अभवन्पन्नगास्त्रस्ता भोगिनस्त्रस्तवासिनः शीघ्रं सर्वाणि यादांसि जङ्मुश्च लवणार्णवं ततो मुहूर्ताद्गरुडं वैनतेयं महाबलं वानराददृशुः सर्वे ज्वलन्तमिव पावकं तमागतमविप्रेक्ष्य नागास्ते विप्रुदुद्रुवुः यैस्तौ ते पुरुषौ बद्धौ शरभूतैर्महाबलौ ततः सुपन्नकाकुत्सौ स्पृष्ट्वा प्रत्यभिनन्दितः विममर्श च पाणिभ्यां मुखे चन्द्रसमप्रभे वैनतेयेन सम्पृष्ट्वा स्तयो संरुरुह्वण सुवर्णे च तनुस्निग्धे तयोराशु बभूवतु तेजो वीर्यं बलं चौज उत्साहश्च महागुणः प्रदर्शनं च बुद्धिश्च स्मृतिश्च द्विगुणा तयोः तावुत्ताप्य महातेज गरुडो वासवोपमौ उभौ तौ सस्वजे हृष्टौ रामश्चैनमुवाचः भवत्प्रसादाद्व्यसनं रावणिप्रभवं महत् आवामहव्यतिक्रान्तौ पूर्ववत् बलिनौ कृतौ यदा तातं दशरथं यदाजं च पितामहं तदा भवन्तमासाद्य हृदयं मे प्रसीदति को भवान् रूपसम्पन्नो दिव्यस्रगणुलेपनः वसानो विरजे वस्त्रे दिव्याभरणभूषिता तमुवाच महातेज वैनतेयो महाबलः पतत्रिराजप्रीतात्मा हर्षपर्याकुलेक्षणः अहं सखा ते काकुत्सा प्रियप्राणो बहिश्चरः गरुत्मानिह सम्प्राप्तो युवयोः साह्यकारणात् असुरा वा महावीर्या दानवा वा महाबलाः सुराश्चापि सगन्धर्वाः पुरस्कृत्य शतक्रतुं नेमं मोक्षयितुं शक्ता शरबन्धं सुदारुणं बलादिन्द्रजिता निर्मितं क्रूरकर्मण एतेनागाखाद्रवेया तीक्ष्णदंष्ट्रा विशोल्बना रक्षो माया प्रभावेन शराभूतास्त्वदाश्रिताः सभाग्यश्चासि धर्मज्ञा रामसत्यपराक्रम लक्ष्मणेन सह भ्रात्रा समरे रिपुघातिना इमं श्रुत्वा तु वृत्तान्तं त्वरमाणोऽहमागतः सहसैवावयोः स्नेहसखित्वमनुपालयन् मोक्षिते च महाघोरादस्मात् सायकबन्धनात् अप्रमादश्च कर्तव्यो युवाभ्यां नित्यमेव हि प्रकृत्या राक्षसाः सर्वे सङ्ग्रामे कूटयोधिनः सूराणां शुद्धभावानां भवतामार्जवं बलं तन्न विश्वसनीयं वो राक्षसाणां रणाजिरे एतेनैवोपमानेन नित्यं जिह्माहि राक्षसाः एवमुक्त्वा तदा रामं सुपर्णस्थ महाबलाः परिष्वज्य स सुस्निग्धमाप्रष्टुमुपचक्रमे सखे राघव धर्मज्ञ रिपूणामपि वत्सल अभ्यनुज्ञातुमिच्छामि गमिष्यामि यदा सुखं
न च कौतूहलं कार्यं सखित्वं प्रतिराघव कृतकर्मारणे वीर सखित्वमनुवेत्स्यसि बालवृद्धावशेषान्तु कृत्वा लङ्कां सरोर्मिभिः रावणं च रिपुं हत्वा सीतां समुपलप्स्यसे इत्येवमुक्त्वा वचनं सुपर्णः शीघ्रविक्रमः रामं च विरुजं कृत्वा मध्ये तेषां वनौकसां प्रदक्षिणं ततः कृत्वा परिष्वज्य च वीर्यवान् जगामाकाशमाविश्य सुपर्णः पवनो यदाः विरुजौ राघवौ दृष्ट्वा ततो वानरयूदप सिंहनादंस्तदा नेदुर्लाङ्गूलान् ददुस्तदा ततो भेरी समाजज्ञोर्मृदङ्गांश्चाव्यनादयन् तत्मुशङ्कान् सम्प्रहृष्टाः श्वेलन्त्यपि यदा पुरम् अस्फोट्य विक्रान्ता वानरा नागयोधिनः द्रुमानुत्पाट्य विविधांस्तस्तु शतसहस्रशः विसृजन्तो महानादं त्रासयन्तो निशाचरान् लङ्काद्वारान्युपाजङ्मुर्योद्धुकामाप्लवङ्गमा ततस्तु भीमस्तमुलो निनादो बभूव शाखा मृगयूदफानां क्षये निदागस्य यदा घनानां नादस्सु भीमो नदतां निशीधे इत्यार्षे श्रीमद् रामायणे आदिकाव्ये वाल्मीकीये युद्धकाण्डे 50 सर्गः इति सम्पूर्णम्। ॐ तत्सत्।